ब्रह्म कृष्णवर्चरार्चरप्रार्चरा अध्यापूर्वसङ्कल्पितप्रकारेण एवं विशेषविशिष्टायां शुभतिथौ यजमानस्याः गोत्रोद्भवस्य यजमानस्य गोत्रोद्भवस्य राकेश कुमार नामधेयस्य धर्मज्ञः सुधाराणी नाम्नः जयेषु नामधेयस्य जहना नाम्नः यजमानं सह कुटुम्बानां क्षेमस्थैर्यधैर्यविजयाभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं चप्पण्णि अक्षय तृतीय पर्वदिन कालसमये ब्राह्मणाय जलसहित बाण्डदान पूर्वक वस्त्रदान पूर्वक ब्राह्मण भोजनार्थं स्वयंपाक दानं तुभ्यमहं संप्रददे नमः जलपात्र తీసుకోండి అడిచేటప్పుడు తినాలి ब्राह्मणाय जलसहित बाण्डदानं तुभ्यमहं संप्रददे नमः दानसात्पुण्यार्थं वस्त्रदानं शतमानं भवति पुरुषश्चतुर्दशकलयः మమ్మీ లక్కీ పిలుస్తున్నాడు నిన్ను. ब्राह्मण भोजनार्थं स्वयंपाकरात्मभ्यमहं संप्रददे नमः చలో వెళ్ళి బ్లెస్సింగ్స్ తీసుకోండి ఒక్కొక్కరు. స్పోర్ట్స్